कृतधर्मानाश्रयन् अप्राकृतनिखिलधर्मरूपमिति निगमप्रतिपाद्यं यत् तच्छुद्धं सा श्रुतिस्तौमि कलिकालतमशन्न द्रष्टित्वा सम्प्रत्यविषयस्तस्य माहात्म्यं समभूद्भुवि दययानुजमाहात्म्यं करिष्यन् प्रकटं हरि वाण्या यदा तदा स्वास्यं प्रादुर्भूतं च तदुक्तम् अपि दुर्बोधम् सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतम् प्रवक्ष्या मे किल ऋषिरग्निकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णास्यं देवता च बीजं कारुणिकप्रभु विनियोगो भक्तियोग प्रतिबन्धविनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशय आनन्दः परमानन्दः श्रीकृष्णास्य सुपानिधि दैवोद्धारप्रयत्नात्मा स्मृतिमात्रातिनाशन श्रीभागवत गुढार्थ प्रकाशनपरायण साकारब्रह्मवादैक पको वेद मारग मायावादनिराकर्ता सर्ववादे निरासत भक्तिमार्गाजमार्तण्ड स्त्रीशूत्राद्युद्रुतीशम अङ्गीकृतेव गोपीश वल्लभीकृतमानव अङ्गीकृतौ समर्यादो महाकारुणिको विभुः अरे दानदर्श महोदारचरित्रवान् प्राकृतानुकृतिराज मोहितासुरमाशुष वैश्वानरो वल्लभाख्य सद्रुपोहितकृत्सता जनशिक्षा कृते कृष्ण भक्तिकृन्निखिलेश्वरः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरु स्वानन्दर पद्म दलायत पलायतविलोचन कृपादृग्दृष्टिसंरृष्ट दासदासी प्रियः पतिः रोषदृक्पात सम्पृष्ट भक्तद्विभक्तसेवित सुखसेव्यो दाराध्यो सरोरुह। उग्रप्रतापो वाप्सीयुः पूरिदाशेषसेवक श्रीभागवत पीयूष समुद्रमदनक्षम तत्सारभूतरासस्त्री भावभूरितविग्रह सान्निध्यमात्रदत्त श्री कृष्णप्रेमाविमुक्तिदत्त दासलिङ्ग्रैकतात्पर्य कृपयैतत्कथाप्रदा विरहानोभवैकाथ सर्वत्यागोपदेशक भक्त्याचारोपदेष्टा च कर्ममार्ग प्रवर्तक यागादौ भक्तिमार्गैक साधनत्वोपदेशः पूर्णानन्दः पूर्णकामो वाग्पतिर्विपुरेश्वर कृष्णनामसहस्रस्य भक्ता भक्तपरायण भक्त्याचारोपदेशार्थ नानावाक्यनिरूपक स्वार्थोज्जिता कियप्राण प्रियस्तादृशवेष्टित स्वदा सार्थकृताशेष साधनः सर्वशक्तिद्रुत भुवि भक्तिप्रचारैक कृते स्वान्वयकृत्थिता स्ववंशे सा शेष स्वमाहात्म्यस्मयापः पतीव्रतापतिः पार लौकिकैर्हि गदानकृत् निगूढा हृदयो नन्य भभक्तेषु भक्तिमार्गे सर्वमार्गलक्षणानुभूति कृष् पृथक्ष्णमार्गोप दृष्टा श्रीकृष्णहार्दवित् प्रतिक्षणैपुञ्जस्त लीलारससुपूरित तत्कथाक्षिप्तचित्तस्तत् विस्मृतान्यं व्रजप्रिय प्रिया व्रजस्थितिः पुष्णीया कर्तार प्रिय भक्तेच्छापुरकः सर्वा ज्ञातलीरोतिमोहन सर्वा सस्तु भक्तमात्रा सस्तः पतितपावन यशोगानसंहृष्ट हृदयाम्बोजविष्टर यशः पीयूषलहरी लामितान्यरसपलीलामृतसात्राद्रि कृताखिशरीरभृत गोवर्धं स्थित्युत्साह करलीला प्रेमपूरित यज्ञभोक्ता यज्ञकर्ता चतुर्वर्कविशारद स्वकीर्तिवर्धनस्तत्व सूत्रभाष्यप्रदर्शक मायावादाख्यतूलादि ब्रह्मवादनिरूपकः अप्राकृताखिला कल्प भूषितः सहज त्रिलोकी भूषणं भूमि भाग्यं सहज सुन्दर अशेषभक्तसम्प्रार्थ्य चरणाब्ज इत्यानन्दनिधे प्रोक्तं नाम्नाष्टोत्तरं शतं श्रद्धा विशुद्धमुद्धीर्य पठत्य नूदिनं जन सतदेकमनः सिद्धिं रुक्तां प्राप्नोत्य संशयं मोक्ष तदा तौ तद्गता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसाशिः इति श्रीमद्ग्निकुमारभुक्तं सर्वोत्तमस्तोत्रं सम्पूर्णं श्रीवल्लभाधीशी